श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविक महिमप्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावकलशजलदावद्वरे वापि यस्याः स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वम्। स्तोतव्यत्वं दिशति भवति देहिभिस्तूयमाना तामेव त्वामनितरगतिः स्तोतुमाशंसमानः। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। यत्सङ्कल्पाद्भवति कमले यत्र देहिन्यमीषां जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समादौ पूर्णं तेजः स्फुरति भवति पादलाक्षारसाङ्कम्। निष्प्रत्यूह प्रणय घटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं शेषश्चित्तं विमलमनसा मौलयश्च श्रुतीनां सम्पद्यन्ते विकरणविधौ यस्य शय्या विशेषाः। उद्देश्यत्वं जननि भजतोः उज्जितोपाधिगान्धं प्रत्यग्रूपे हविषि युवयोः एकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैः नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन्मानसं नः। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धम् मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं
विश्वाधीश प्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्याः दधति युवयोः अक्षसारप्रचारम् अस्येषाना त्वमसि जगतः संश्रयन्ती मुकुन्दम् लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथम् किं तैरन्तःकलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचक्ष्युस्त्वां प्रियसहचरीम् ऐकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्रात्वमन्यीयसे त्वं दूरोक्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः दत्ते शोभां हरिमरकते तावकी मूर्तिराध्या तन्वी तुङ्गस्तनभरणता तप्तजाम्बूनदाभा यस्यां गच्छन्त्युदयविलयैः नित्यमानन्दसिन्धौ इच्छावेगोल्लसितलहरी विभ्रमं व्यक्तयस्ते आसंसारं विततमखिलं वाङ्मयं यद्विभूतिः यद्भ्रूभङ्गात् कुसुमधनुषः किङ्करो मेरुधन्वा यस्यां नित्यं नयनशतकैः एकलक्षो महेन्द्रः पद्मे तासां परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णाम् अम्बोराशेरधिगत सुधा सम्प्लवादुत्थितां त्वां पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लुप्तारम्भाः कनककलशैः अभ्यषिञ्चन् गजेन्द्राः आलोक्य त्वाममृतसहजे विष्णुवक्षस्थलस्थां शापाक्रान्ताः शरणमगमन्
लब्ध्वा भूयस्त्रिभुवनमिदं लक्षितं त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयां सम्पदं निर्विशन्ति। आर्तत्राणव्रतिभिः अमृतासारनीलाम्बुवाहैः अम्भोजानामुषसि मिषताम् अन्तरङ्गैरपाङ्गैः यस्यां यस्यां दिशि विहरते देवि दृष्टिस्त्वदीया तस्यां तस्यामहमहमिकां तन्वते सम्पदोघाः। योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तं धर्मं प्राप्तुं प्रथममिह ये धारयन्ते धनाय तेषां भूमेर्धनपतिगृहात् अम्बरादम्बुदेर्वा धारा निर्यान्ति अधिकमधिकं वाञ्छितानां वसूनाम्। श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचां चूडापीडं तव पदयुगं चेतसा धारयन्तः छत्रच्छाया सुभगशिरसः चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताः स्रग्विणः सञ्चरन्ति। ऊरीकर्तुं कुशलमखिलं जेतुमादीनरादीन् दूरीकर्तुं दुरितनिवहं त्यक्तुमाद्याम् अविद्याम् अम्बस्तम्भावधिक जननग्रामसीमान्तरेखाम् आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते। जाताकांक्षा जननि युवयोः एकसेवाधिकारे मायालीढं विभवमखिलं मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलं वैदिकं धर्मसेतुम्।
ते वेदेवि त्रिदश महिला मौलिमालार्चितं ते सिद्धिक्षेत्रं शमितविपदां सम्पदां पादपद्मं यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरं वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः। सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैः अमृतलहरीलब्ध सब्रह्मचर्यैः घर्मे तापत्रयविरचिते गाढतप्तं क्षणं माम् आकिञ्चन्यग्लपितवनघैः आर्द्रयेथाः कटाक्षैः। सम्पद्यन्ते भवभय तमीभानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किं त्वाम् अहमिह यतः शीतलोधारशीला भूयो भूयो दिशसि महतां मङ्गलानां प्रबन्धान्। माता देवी त्वमसि भगवान् वासुदेवः पिता मे जातः सोऽहं जननि युवयोः एकलक्ष्यं दयायाः दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वं किं ते भूय प्रियमिति किल स्मेरवक्त्रा विभासि। कल्याणानाम् अविकलनिधिः कापि कारुण्यसीमा नित्यामोदा निगमवचसां मौलिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्तां सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः। उपचित गुरुभक्तेः उत्थितं वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानं प्रजानां
सरसिजनिलयायाः स्तोत्रमेतत्पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।